तत्सत् श्रीमते रामचन्द्राय नमः। श्री गणपतये नमः। कराग्रे वसते लक्ष्मी करमध्ये सरस्वती करमूले स्थितो ब्रह्मा प्रभाते करदर्शनम्। समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कौशलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजा। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शिलाभिश्च प्रहरतः पादपैश्च सहस्रशः। अर्दयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसाम्। श्रीराम जय राम जय जय राम। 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 नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोस्तु रुद्रेन्द्रयमानिलेभ्यो नमोस्तु चन्द्रार्कमरुद्गणेभ्यः
नमोऽस्तु चन्द्रार्कमृदगणेभ्यः रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणवामि पुनः पुनः सुग्रीवं वायुसूनुं च प्रणवामि पुनः पुनः उल्लङ्घ्य सिन्धो सलिलं सनीलं यशोकवह्निं जनकात्मजाया आदाय तेनैव ददाह लङ्काम् नमामि तं प्राञ्जलिराञ्जनेयम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिम् बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् हनुमानञ्जने सूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखा पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः श्रीमते हनुमते नमः। कौसल्या सुप्रजा राम पूर्वा संध्या प्रवर्तते उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम् ज्ञानमुद्राधरं रामम् सच्चिदानन्दविग्रहम् ब्राह्मे मुहूर्ते चोत्थाय चिन्तयेद् रघुनन्दनम्। अथ श्री विश्वामित्रकृतः श्रीराम प्रातस्तवः। प्रातः स्मरामि रघुनाथ मुखारविन्दम् मन्दस्मितं मधुरभाषि विशालभालम् कर्णावलम्बिचल कुण्डलशोभिगण्डम् कर्णान्तदीर्घनयनं नयनाभिरामम्।
प्रातर्भजामि रघुनाथ करारविन्दम् रक्षोगणाय भयदं वरदं निजेभ्यः यद राज्य संसदि विभज्य महेश चापम् सीताकरग्रहण मंगलमापसद्य प्रातर्नमामि रघुनाथ पदारविन्दम् वज्रांकुशादि शुभरेखिसुखा वहं मे योगीन्द्र मानस मधुव्रत सेव्यमानम् शापापहं सपदि गौतम धर्मपत्न्या प्रातः श्रये श्रुतिनुतां रघुनाथ मूर्तिम् नीलाम्बुदोत्पलसिते तररत्ननीलाम् आमुक्तमौक्तिकविशेषविभूषणाढ्याम् ध्येयां समस्तमुनिभिर्निजमुक्तिहेतुम् प्रातर्वदामि वचसा रघुनाथ नाम वाग्दोषहारि सकलं शमलं निहन्त्रि यत्पार्वती स्वपतिना सह भोक्तुकामा भक्त्या सहस्रहरिनाम समम् जजाप यश्लोकपञ्चकमिदं मनुजा पठेयुः नित्यं प्रभातसमये पुरुषः प्रबुद्धः श्रीराम किंकरजनेषु त एव मुख्या भूत्वा प्रयान्ति हरिलोकमनन्यलभ्यम्। अथ प्रातःकालीन श्री सीतास्तवः। प्रातर्नमामि रघुनायक वल्लभाया वज्रांकुशादिलसितं हि पदारविन्दम् दिव्यं महामुनिमनो भ्रमराभिसेव्यम् पापापहं सुखदमुक्तिकरं प्रणामा प्रातर्भजामि मिथिलेश सुतां कराब्जं रक्तं सुरम्य विमलं शुचिकोमलं च
आपद्गताभयकरं भयदं भयानामालम्बनं च वरदं पदमाश्रितानाम् प्रातः स्मरामि वसुधातनयामुखाब्जं हास्यश्रिया विलसितं सुविशालनेत्रं मञ्जुस्वनस्य जनकं जन्मोदहेतुं बिम्बाधरं रुचिरकुण्डलरम्यगण्डम् प्रातःश्रयामि वसुधातनयां च दिव्यां विद्युल्लताद्युतिमतीं सुषमानिधानम् दिव्यैर्विभूषणपटैः सुविभूषिताङ्गीम् ध्येयामनुग्रहमयीं मुनिभिः सुमुक्त्यै प्रातर्वदामि मिथिलेश्वरकन्यकाया सीतेति नाम निखिलाघरं जनानाम् प्रेम्णा सकृच्च कथितं यमयातनाहृन् मुक्तिप्रदं सकलसौख्यकरं पवित्रम् वैष्णवभाष्यकार श्री वैष्णवाचार्य निर्मितं सीतास्तवमधीयानायान्तु सीता प्रसन्नताम्। अथ परमधाम श्री अयोध्यादिप्रपत्तिः श्रीरामसारसंग्रहे श्री अयोध्यायै नमः। श्री शरयूदेव्यै नमः। श्री कनकभुवनविहारिणे नमः। श्रीमते हनुमते नमः। श्री नागेश्वराय नमः। सौवर्णचित्रां मणिरत्नचित्रां चिन्तामणीनां सुगृहैर्विचित्राम् सच्चिद्घनानन्दमयीमयोध्यां श्रीरामरूपां शरणं प्रपद्ये। न तत्र शोको न जरा न मृत्युर्न कालमाया प्रलयादिविभ्रमः रमेत रामेण तत्र गत्वा स्वरूपतां प्राप्य चिरं निरन्तरम्। नमाम्ययोध्यां सरयूं सरिदवरां नमामि रङ्गं रघुवंशजेश्वरम् अजाब्धिचन्द्रं नृपवर्यभूषणं
नृपस्य सर्वां महिषीं नमाम्यहम्। नमामि रामं रघुवंशभूषणम् नमामि सौमित्रिमतीव सुन्दरम्। नमामि श्रीमद्भरतं कृपानिधिम्। नमामि शत्रुघ्नमुदारदर्शनम्। नमामि सीतां रघुवंशजप्रियाम्। नमामि रामानुजवल्लभोर्मिलाम्। नमाम्यहम् कैकेयीनन्दनप्रियाम्। शत्रुघ्नपत्नीं श्रुतिकीर्तिमाश्रये। नमाम्यहम् मारुतसूनुमाञ्जनम्। श्रीजानकी जीवन जीवन प्रियम्। सौमित्रिमित्रम् कपिराजवल्लभम्। श्रीरामदूतम् शरणं व्रजाम्यहम्। श्रीरामदूतम् शरणं व्रजाम्यहम्। श्रीराम जय राम जय जय राम। श्रीराम जय राम जय जय राम। हरि ओम तत्सत्। अथ श्री गिरिराज गोवर्धन प्रातः स्मरणम्। विष्णुस्वरूपं हरिदासवर्यं क्रोडे सदा क्रीडितकृष्णचन्द्रं। गोगोपगोपी नवनन्दपूज्यं। गोवर्धनं तं शिरसा नमामि। श्रीकृष्णपादाङ्कितशैलराजम् पञ्चामृतस्नापितदिव्यगात्रम्। श्रीभक्तसिद्धैर्नितसेव्यमानम्। गोवर्धनं तं वचसा वदामि। गोवर्धनाथं व्रजधाम संस्थं। चिन्तामणिं श्री गिरिराजप्रस्थम्। अस्मिन् युगे वाञ्छितपूरकं श्री गोवर्धनं तं मनसा स्मरामि। इन्द्रस्य कोपात् ब्रजलोकत्राता। धर्मार्थकामान् इन्द्रस्य कोपात् ब्रजलोकत्राता। धर्मार्थकामान् सह भक्तिदाता। देवस्य देवो धातुश्च धाता। दीनानुरक्तस्य पिता च माता।
येषां सश्रद्धा गिरिसन्निवासः चित्तेषु तेषां हरिदेववासः कुर्वन्तु हे देवदया प्रयासः भूयास्म गोवर्धनदासदासा अनन्यभक्तास्तव पादसंश्रया धूलौ लुठन् त्वां प्रणमन्ति नित्यं ते दर्शनं स्पर्शन चिन्तनं च प्रदक्षिणं कामदुघं प्रकीर्तितम् यथा तथा त्वामवलोकयन् प्रभो वदेम ते कीर्तिमनूदितां प्रियां गिरीश शैलेश नगाधिराज हे गणेश दासस्य शृणोतु प्रार्थना गणेश दासस्य शृणोतु प्रार्थना। इति श्री सद्गुरुदेव श्री गणेश दास भक्तमाली विरचिता श्री गिरिराज गोवर्धन स्तुति। हरि ओम तत्सत्। अथ वृंदावन स्मरणम्। राधा करावचित पल्लव वल्लरी के राधा पदांक विलसन मधुरस्थली के राधा यशो मुखर मत खगावली के राधा विहार विपिने रमतां मनो में राधा विहार विपिने रमतां मनो में राधा विहार विपिने रमतां मनो में। वृंदावनं गोवर्धनम् यमुना पुलिनानि च वीक्ष्यासीदुत्तमा प्रीति राम माधवयोर्नृप। श्री ब्रजवसुंधरायै नमः। अथ श्री यमुना स्मरणम्। श्रीमद्वल्लभाचार्य महाप्रभु विरचित श्री यमुनाष्टकम्। नमामि यमुनामहम् सकल सिद्धि हेतुं मुदा मुरारिपद पंकज स्फुरद मंदरेणुत्कटाम् तटस्थ नवकानन प्रकटमोद पुष्पाम्बुना सुरासुरसुपूजित स्मरपितुश्रियम् बिभ्रतीम् कलिन्दगिरिमस्तके पतदमन्दपूरोज्ज्वला विलास गमनोल्लसत् प्रकट गंध शैलोन्नता विलास गमनोल्लसत् प्रकट गंध शैलोन्नता
सघोष गतिदन्तुरा समधिरूढ़ दोलोत्तमा मुकुंदरति बरधनी जयति पद्मबंधो सुता भुवं भुवन पावनी मधिगता मनेकस्वनैः प्रियाभिरिव सेवितां शुकमयूरहंसादिभिः तरंगभुज कंकण प्रकट मुक्तिका बालुकाम् नितंब तट सुंदरीं नमत कृष्ण तुल्य प्रियाम् अनंत गुण भूषिते शिव विरंचि देवस्तुते घना घन निभे सदा ध्रुव पराशराभीष्टदे विशुद्ध मथुरा तटे सकल गोप गोपी व्रते कृपा जलधि संसृते मम मनः सुखं स्थीयताम् नमोस्तु यमुने सदा तव चरित्रमत्यद्भुतम् न जातु यमयातना भवति ते पयपानतः यमोऽपि भगनेषु तान् कथमुहन्ति दुष्टानपि प्रियो भवति सेवनात् तव हरेर्यथा गोपिका ममास्तु तव सन्निधौ तनुनवत्वमेतावता न दुर्लभतमारतिर्मुररिपौ मुकुन्द प्रिये अतोस्तु तव लालना सुरधुनी परं संगमात् तवैव भुवि कीर्तिता न तु कदापि पुष्टिस्थितैः स्तुतिं तव करोति कः कमलजासपत्नी प्रिये हरेर्यदनुसेवया भवति सौख्यमामोक्षतः इयं तव कथाधिका सकल गोपिका संगमस्मरश्रम जलाणुभिः सकल गात्र जय संगमः तवाष्टकमिदं मुदा पठति शूरसूते सदा समस्त दुरितक्षयो भवति वै मुकुन्दे रतिः तया सकल सिद्धयो मुररिपुश्च सन्तुष्यति स्वभाव विजयो भवेत् वदति वल्लभ श्री हरे हरिशरणं श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम। अथ श्री सुरभि प्रातः स्मरणम् श्री सुरभ्यै नमः। प्रातर्भजामि सुरभिं भवतापहन्त्रीं देवर्षि सिद्ध नर किन्नर पालयित्रीं
ब्रह्मेश विष्णुमुनि मोहन हव्यदात्रीं कव्यप्रदां भगवतीं प्रणतोऽस्मि नित्यम् प्रातः स्मराम्यघहरां जगदम्बिकां गामाश्रित्य विश्वसकलं लभतेऽर्थसिद्धिं यस्याः पुरोद्भवरजः परमं पवित्रं गव्यं पुनाति भुवनं प्रणतोऽस्मि नित्यम् प्रातर्नमाम्यजसुतां परमां परेशामग्न्यां सुरासुरनुतां वरदां वरेण्यां विद्यार्थसिद्धि पशुपुत्रयशो विधात्रीं श्यामामनन्तफलदां प्रणतोऽस्मि नित्यम् यः पठेत् प्रातरुत्थाय गवां स्तवनमुत्तमम् सर्वसिद्धिकरे तस्य यशो विजयभाग् भवेत्। नमो गोभ्यः श्रीमतीभ्यः सौरभेभ्य एव च नमो ब्रह्मसुताभ्यश्च पवित्राभ्यो नमो नमः। त्वं माता सर्वदेवानां त्वं च यज्ञस्य कारणं त्वं तीर्थं सर्वतीर्थानां नमस्तेस्तु सदा नघे। यया सर्वमिदं व्याप्तं जगत्स्थावरजङ्गमं तां धेनुं शिरसा वन्दे भूतभव्यस्य मातरम्। गावो ममाग्रतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे हृदये सन्तु गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा यदा कुरुते पापं तस्मात् स परिमुच्यते। श्रोत्रियं शुभगां गाञ्च अग्निमग्निचितं तथा प्रातरुत्थाय यः पश्येदापद्भ्यः स प्रमुच्यते। श्रीशुरभ्यै नमः। श्रीशुरभ्यै नमः। श्रीशुरभ्यै नमः। अथ प्रातः तुलसी स्मरणम्। ॐ ह्रीं श्रीं वृन्दावन्यै स्वाहा। श्रीतुलस्यै नमः। महाप्रसादजननी सर्वसौभाग्यवर्धिनी आधिव्याधहरां नित्यं तुलसी त्वां नमाम्यहम्। या दृष्टा निखिलाघसङ्गशमनीं स्पृष्टावपुष्पावनीं रोगाणामभिवन्दिता निरसनीं सिक्तान्तकत्रासिनीं प्रत्यासक्तिविधायिनीं भगवतः कृष्णस्य संलोपिता न्यस्तात्तच्चरणे विमुक्तिफलदा
तस्यै तुलस्यै नमः। तस्यै तुलस्यै नमः। तस्यै तुलस्यै नमः। अथ प्रातः नारायणस्मरणम्। आचार्यमयूखे भगवान् व्यासः प्रातः स्मरामि भवभीतिमहार्तिशान्त्यै नारायणं गरुडवाहनमब्जनाभम् ग्राहाभिभूतवरवारणमुक्तिहेतुम् चक्रायुधं तरुणवारिजपत्रनेत्रम् प्रातर्नमामि मनसा वचसा च मूर्ध्ना पादारविन्दयुगलम् परमस्य पुंसः नारायणस्य नरकार्णवतारणस्य पारायणप्रवणविप्रपरायणस्य प्रातर्भजामि भजतामभयङ्करं तम् प्राक्सर्वजन्मकृत पापभयापहत्यै योग्राहवक्रपतिताङ्घ्रिगजेन्द्रघोर शोकप्रणाशनकरो धृतशङ्खचक्रः श्लोकत्रयमुदं पुण्यं प्रातः प्रीतः पठेन्नरः लोकत्रयगुरस्तस्मै दद्यादात्मपदं हरिः। अथ प्रातः गणेशस्मरणम्। सद्धर्मचिन्तामणौ प्रातः स्मरामि गणनाथमनाथबन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डा माखण्डलादिसुरनायकवृन्दवन्द्यम् प्रातर्नमामि चतुराननवन्द्यमान मिच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोक दावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशनहव्यवाः मुत्साहवर्धनमहं सुतपीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। अथ प्रातः सूर्यस्मरणम्। सद्धर्मचिन्तामणौ प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं विमण्डलमुचोऽथ तनुर्यजुंषि सामान्यस्य किरणाः प्रभवादिहेतुब्रह्यो हरात्मकमलक्ष्यमचिन्त्य रूपम् प्रातर्नमामि तरणिं तनुवाङ्मनोभिर्
ब्रह्मेन्द्रपूर्वविबुधैर्नुतमार्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतम् त्रैलोक्यपालनपरं त्रिगुणात्मिकं च त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिम् पापोघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिम् गोकण्ठबन्धनविमोचनमादिदेवम् श्लोकत्रयमिदं मानो प्रीतः प्रातः पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात्। अथ प्रातः देव्या स्मरणम् सद्धर्मचिन्तामणौ प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणां भवतीं परेशाम्। प्रातर्नमामि महिषासुरचण्डमुण्ड शुम्भासुरप्रमुखदैत्यविनाशदक्षाम् ब्रह्मेन्द्ररुद्रमुनिमोहनशीललीलाम् चण्डीं समस्तसुरमूर्तिमनेकरूपाम्। प्रातर्भजामि भजतामभिलाषदात्रीम् धात्रीं समस्तजगतां दुरितापहन्त्रीम् संसारबन्धनविमोचनहेतुभूताम् मायां परामधिगतस्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्चण्डिकायाः पठेन्नरः सर्वान् कामानवाप्नोति विष्णुलोके महीयते। अथ प्रातः शिवस्मरणम् सद्धर्मचिन्तामणौ प्रातः स्मरामि भवभीतिहरं सुरेशम् गंगाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदा भयहस्तमीशम् संसाररोगहरमौषधमद्वितीयम्। प्रातर्नमामि गिरिशं गिरिजार्धदेहम् सर्गस्थितिप्रलयकारणमादिदेवम् विश्वेश्वरं विजितविश्वमनोभिरामम् संसाररोगहरमौषधमद्वितीयम्। प्रातर्भजामि शिवमेकमनन्तमाद्यम् वेदान्तवेद्यमनवं पुरुषं महान्तम् नामादिभेदरहितं च विकारशून्यं संसाररोगहरमौषधमद्वितीयम्। प्रातः समुत्थाय शिवं विचिन्त्य श्लोकत्रयं ये नुदिनं पठन्ति ते दुःखजाते बहुजन्म संचितं हित्वा पदं यान्ति तदेव शम्भो। अथ श्री प्रातः हनुमत्स्मरणम् प्रातः स्मरामि
हनुमन्तमनन्तवीर्यं श्रीरामचन्द्रचरणाम्बुजचञ्चरीकं लङ्कापुरे दहन नन्दितदेववृन्दं सर्वार्थसिद्धिसदनं प्रथितप्रभावम्। श्रीमते हनुमते नमः। वामन पुराणे प्रातः गृहस्मरणं ब्रह्मा मुरारिस्त्रिपुरान्तकारी भानुः शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे मम सुप्रभातम्। प्रातः ऋषिस्मरणं भृगुर्वसिष्ठः क्रतुरङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः रैभ्यो मरीचिश्च वनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरी पिङ्गलौ च सप्तस्वराः सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवाः सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। पृथिवी सगन्धा सरसास्तथापः स्पर्शी च वायुर्ज्वलितं च तेजः नमः शब्दा महतः सदैव कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठेत् स्मरेद्वा शृणुयाच्च तद्वत् दुःस्वप्ननाशस्त्विह सुप्रभातम् भवेच्च नित्यं भगवत्प्रसादात्। पुण्यश्लोकस्तुतिः आचार्यमयूखे पुण्यश्लोक